नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वाधिरच्युतः वृषा कपिरमेयात्मा सर्वयोगविनिसृतः। अधुना सिद्धः इति विषये चर्चा करणीया। गतपर्याये सर्वेश्वरः इति विषये द्विवारं चर्चायामपि तद्विषये चिन्तितम् आसीत्। अद्य सिद्धः विषये अपि किञ्चित् चिन्तितं। सिद्धः इति वदामः चेत् मनसि किम् आगच्छति? मन में क्या आता है? सिद्धः, मैं रेडी हूँ, सिद्ध हो गया हूँ, अहम सिद्धः। अथवा भोजनं सिद्धं, भोजन सिद्ध हो गया, एवं सिद्धः इति एकं। पुनः सिद्धिः इति किञ्चित् किमपि वदन्ति। सिद्धपुरुषः, सिद्धः, सिद्धपुरुष कोई इत्युक्ते तस्य कृते ज्ञानं सिद्धमस्ति, ज्ञान उसके लिए रेडी हो गया है। जैसे भोजन रेडी हो जाता है, ज्ञानं सिद्धः अस्ति अथवा सः सिद्धः अस्ति इत्युक्ते तस्य सः सिद्धः भवितुं न सक्सेस्फुल् इत्यपि यथा वदन्ति, सक्सीड् इति, सक्सेस्फुल् इति। सक्सीड् इत्युक्ते सिद्धि, सक्सेस् लब्धम् इति। तथैव सिद्धिः लब्धा इति। सक्सेस् मिल गया, वो सक्सेस्फुल अथवा सक्सीड इति यथा वदन्ति, तथैव सिद्धिः लब्धा, इसीलिए वो सिद्ध है। पुनः तत्र अष्टसिद्धिः इति एवं शृणुमः। अष्टसिद्धियों से सिद्ध हो गया। अष्टसिद्धि इत्युक्ते अणिमा, महिमा, लघिमा, गरिमा, इतोपि किमस्ति? एवं किमपि अष्टसिद्धयः इत्यपि वदन्ति। 8 सिद्धियों के बारे में भी वर्णन है। पुनः सिद्धा इति विषये बहूनि तत्र स्मरणे आगच्छति। तत्र मुख्यतया किमस्ति? साध्यं, साधनं, साध्यं, साधनं, सिद्धिः। साध्यं, साधनं, सिद्धिः नास्ति। साधकः, साध्यं, साधनम् इति त्रयं भवति। साधकः, साध्यं, साधनं। साधकः इत्युक्ते अधुना भोजनम् इति साध्यम् इति चिन्तयामः। साध्यं नाम भोजन होना, होने वाला चीज, हो जाना चाहिए, हो जाने वाला चीज भोजनम् इति। तत्र साधनं किमस्ति? भोजन हो जाने के लिए साधन क्या क्या है? किंचित पात्रम, अग्निः, एतत् सर्वं साधनम् इति। साधकः यः पाकं करोति सः साधकः। भोजनं साधयति इति साधकः, भोजन साधकः। अथवा पुनः भोजनस्य साधनं, तस्य सहकारार्थं यद्भवति, साधनं, साधकः, साध्यं। साध्यं नाम भोजनं, भोजन साध्य है। पुनः यदि भोजनं तत्र पाचकस्य साधनस्य कार्यं सिद्धं भवेत्, का साधन का कार्य, साधन का साधनता सिद्ध होना चाहिए। इत्युक्ते यदि अग्निः सम्यक् न ज्वलति तर्हि तत् साधनं साधनं न भवति। अग्नि अच्छे तरीके से जलता नहीं है तो वो साधन साधन नहीं बनता है। वो साधन अच्छा साधन हो जाना चाहिए, वही एक तरीके का सिद्धि, तस्य सिद्धिः अस्ति। साधनं साधनं भवति चेत् साधनस्य सिद्धि, साधनं सिद्धं भवेत्, साधन सिद्ध होना चाहिए अच्छे तरीके से। पुनः साधकः सिद्धः भवेत्। साधकस्य अनारोग्यः अस्ति, सः सिद्धः नास्ति भोजनं कर्तुं, तर्हि तथापि साध्यं न भवति, भोजनं न भवति। पुनः साध्यमपि सिद्धं भवेत्, साध्य भी सिद्ध होना चाहिए। साधनमस्ति, साधकः अस्ति, साधनं स्वीकृत्य साधकः बहु कार्यं करोति, किन्तु भोजनं सिद्धमेव न भवति इति चेत् इतोपि न सिद्धम् इति।
अभी तक सिद्ध नहीं हुआ, तर्हि सिद्धं सिद्धः इति। साधनं साध्यं साधनं साध्यं साधकः एवं न सिद्धि हाँ ज्ञानं ज्ञानं ज्ञेयं ज्ञाता एवं हाँ एवं ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्मचोदना इति तत्र आम् भगवद्गीतायाम् आगतं। आम् तत्र किमस्ति श्लोकः, पूर्णश्लोकः? ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्मचोदना इति किमपि। त्रयोदश कः हम्म, अध्याये अस्ति? प्रायशः त्रयोदश अध्याये अस्ति खलु ज्ञानं ज्ञेयं कः अध्यायी तत् तत्र किमस्ति? अध्यायसङ्ख्या अष्टादशे अष्टादशः श्लोकः। ओ अष्टादश श्लोक करणं कर्म कर्तेति त्रिविधः कर्म संग्रहः। कर्म तीन प्रकार के होता है। करणं कर्म कर्तेति त्रिविधः कर्म संग्रहः। तत्र किमपि आम् अष्टादशे ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्मचोदना करणं कर्म कर्तेति त्रिविधः कर्मसङ्ग्रहः हा, इत्युक्ते सर्वं त्रिविधं भवति। साधनं सिद्धिः, किन्तु सिद्धः इति भवितुं किं किं सिद्धं भवेत् इत्युक्ते कर्ता अपि करणमपि सिद्धं भवेत्, कर्ता अपि सिद्धः भवेत्। पुनः कर्म अपि सिद्धं भवेत्। जो कर्म है वो भी सिद्ध होना चाहिए। यथा भोजनं करोमि इति कर्म, अहं पाकं करोमि, अहं भोजनं पाचयामि इति कर्म। तत्र भोजनम् इति कर्म, भोजनं सिद्धं भवेत्। पाचकः पाकार्थं सिद्धः भवेत्। अहं अग्निना अग्निः अपि सम्यक् रूपेण सिद्धः भवेत्। तर्हि एव सिद्धिः इति। सर्वत्र सिद्धता भवति चेत्, सिद्धिः भवति चेत् सिद्धः इति। अ, तथैव एतत्तु भोजनस्य विषये उक्तम्। एवं अ, जीवनम् एवं बहुविध तत्र सिद्धिः इति विषये किञ्चित्, सिद्धः इति विषये किञ्चित् अस्माकं बुद्ध्यनुगुणं चिन्तितमस्ति। पुनः तत्र भगवद्गीतायां पार्श्वे तस्य समीपे एव के श्लोकाः सन्ति? पुनः तत्र त्रि त्रिविध अस्ति खलु ज्ञानं कर्म च कर्ता च त्रिधेव गुणभेदतः प्रोच्यते गुणसङ्ख्याने यथा शृणु तान् अपि तर्हि एवं साधनं साधकः तत् सर्वमपि त्रिविध भवति सत्त्व श्लोकसङ्ख्या हा अष्टदश नवदश भवान् उक्तवान् सत्यमस्ति अष्टादश अध्याये अष्टादश श्लोक संख्या हे नास्ति, अष्टादशे ज्ञान सत्कारमानपूजार्थम् इति अस्ति अष्टादश न श्लोक। न मम पुस्तके तु अष्टादश श्लोक एव अस्ति ज्ञानं तत्पूर्वतनश्लोकः कः? अस्य नाहं कृतो भावो बुद्धिः यस्य न लिप्यते हत्वापि स इमां लोकान् न हन्ति न निबध्यते सप्तदश श्लोक एवम् अस्ति हम्म, अष्टादश श्लोक ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्मचोदना करणं एवमस्ति वा? कर्म इति। हा अष्टादश वा अष्टविंशति वा? न अष्टादश मम समीपे हस्ते पुस्तकमस्ति अष्टादश अध्याये तत् अष्टादशे अध्याये सप्तदश यस्य नाहं कृतो भावो ज्ञानं। हाँ, लब्धं। हाँ त्रिविधा कर्मचोदना करणं कर्म कर्तेति त्रिविधः कर्मसङ्ग्रहः। ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः प्रोच्यते गुणसङ्ख्याने यथावत् शृणु तान्यपि। सर्वभूतायेषु येनैकं भावमव्ययमीक्षते अविभक्तं विभक्तेषु तज्ज्ञानं सत्। यस्य नाहङ्कृतो भावो बुद्धिर्यस्य न लिप्यते तत्रैव सति कर्तारम् आत्मानं केवलं तु यः। अस्तु, अधुना कुत्र पश्यामः?
सिद्धः इति विषये वयं कोशे किञ्चित् पश्यामः किं लभ्यते इति। सिद्धः इति एकम् अस्ति तत्र। सिद्धं, सिद्धः, सिद्धः इति त्रिषु लिङ्गेषु अपि वर्तते, पुल्लिङ्गेऽपि अस्ति। सिद्धम् इति सिद्ध प्लस् क्तः सैन्धवलवणम् इति। सिद्धम् इत्युक्ते सैन्धवलवणम्, कोई सैंधव लवण को सिद्ध कहा जाता है इति। राजनिर्घंटः, राजनिर्घंट कोई ऐसा सैंधव लवणम सिद्धम इति। सिद्धः पुल्लिङ्गस्य शब्दः सिद्ध। देवयोनि विशेषः, कोई देवयोनि विशेष इत्यमरः। स तु अणिमादिगुणोपेतो विश्वासु विश्वावसु प्रभृतिः इति भारतः। भारत भरतः किं वदति? भरत क्या कहता है? सिद्धः स तु अणिमादि गुणोपेतो, अणिमादि गुण से उपेत होकर विश्वावसु प्रभृतिः। विश्वावसु इत्युक्ते अहं न जानामि। प्रभृतिः इति भारतः। यथा कुमारे उद्वेजिता विष्टभराश्रयन्ते शृङ्गाणि यस्या तपवन्ति सिद्धाः, यस्या तपवन्ति सिद्धाः व्यसादिः, व्यासादिः, व्यासादि जनाः सिद्धाः इति। व्यासादि जो मुनि है उनको सिद्ध कहा जाता है। एवं अस्ति तत्र विष्कम्भादि सप्तविंशति योगान्तर्गतैः गतैकविंशयोगः। सप्तविंशति 27 योगा जो 37 इति वदन्ति वा, 27 योगों में 21 तत्र एकविंशतितमः योगः। विष्कम्भः प्रीतिरायुष्मान् सौभाग्यशोभनस्तथा अतिगण्डः सुकर्मा च धृतिशूलस्तथैव च गण्डो वृद्धिर्ध्रुवश्चेति व्याघातो हर्षणस्तथा वज्रसिद्धिव्यतीपातो इति तत्र आगच्छति। वज्रसिद्धव्यतीपातः इति वज्रसिद्धयोगः इति योगः आगच्छति। तत्र विष्कम्भयोगः, प्रीतियोगः, आयुष्मान् योगः, सौभाग्ययोगः, अतिगण्डयोगः, सुकर्मयोगः, धृतियोगः इत्येवं सप्तविंशतियोगाः सन्ति। प्रतिनित्यं तत्र पञ्चाङ्गेषु आगच्छति। तिथिवारनक्षत्रयोगकरण इति सन्ति। तत्र सिद्धः इति कश्चन योगः अस्ति, कोई एक योग इति मेदिनी मेदिनी एवं वदति। मेदिनी कोशः तत्र जातफलं, तत्र जातफलं। ओहो, तस्मिन् योगे किं फलं जायते, क्या फल होता है? जितेन्द्रिय सर्वकला निधानो गौरोति शूरो मधुरो विनीतः। जितेन्द्रियः सर्वकलानिधाने गौरोति, गौरः अतिशूरः मधुरः विनीतः सत्योपपन्नः कृतभूरि भोगः यस्य प्रसूतौ किल सिद्धयोगः इत्युक्ते यस्य प्रसूतिकाले इत्युक्ते जन्मकाले सिद्धयोगः इति यदि भवति, सिद्धयोग यदि होता है तो जितेंद्रिय होता है वो। एवमपि अत्र उच्यमानम् अस्ति। जितेन्द्रियः सर्वकलानिधानः, सर्वविधकलानिधानः। गौरः, गौरः इत्युक्ते किञ्चित् श्वेतः भवति इति। अतिशूरः, अत्यन्तं शूरः भवति। मधुरः, मधुरः भवति। विनीतः, विनयशीलः। नयति, सत्यं नयनं कर्तुं सः व्यवहारं करोति। तादृशं व्यवहारं करोति सः विनयः। सत्यं नयति, विनीतः, ले जाने वाला सत्य को विनीतः। सत्योपपन्नः, सत्य उपपन्नः। कृतभूरि भोगः, भोगमपि सम्यक् भूरि सः करोति, सुखभोगम्।
यस्य प्रसूतौ किल सिद्धयोगः इति कोष्ठीप्रदीपः इति किमपि अस्ति, तत्र दत्तमस्ति। व्यवहारः इति, व्यवहारः इति शब्दरत्नावली, व्यवहार को भी सिद्ध एवं सिद्धः इत्युक्ते व्यवहारः। कृष्णधू धुस्तूरः, कृष्णधुस्तूरः गुडः इत्युक्ते गुड़ को भी सिद्ध कहा जा रहा है। इति राजनिर्घण्टः एवमपि अर्थं वदति इति अस्ति अत्र। अस्तु, सिद्धः त्रि त्रिषु लिङ्गेषु प्रसिद्धः इत्येकम् अर्थः अस्ति। प्रसिद्धः, प्रकृष्टेन सिद्धः अस्ति सः, इत्येवं प्रसिद्धः, तत्रापि सिद्धशब्दः अस्ति। यथा भागवते एवं तु लोकसिद्धाभिः, एवं तु लोकसिद्धाभिः क्रीडाभिश्चेरतुर्वने, क्रीडाभिश्चेरतुर्वने नित्य इत्येवं किमपि अस्ति। एवं तौ लोकसिद्धा, लोकसिद्धाभिः, लोक में प्रसिद्ध उन दोनों सिद्धाभिः, सतोदितं तौ तान् तेन तौ तौ सिद्धाभिः, तेन सिद्धाभिः क्रीडाभिः, सिद्धाभिः क्रीडाभिः च, क्रीडाभिश्च चरतु, चरतुर्वने, चरतु, चर चरतुः इत्युक्ते तौ, वो दोनों लोक सिद्ध, जो उस लोक में सिद्ध क्रीड़ा जो होता है उसके साथ वहां भ्रमण करते थे एवं किमपि अस्ति। वो कः दोनों को को प्रायशः द्वे कृष्ण बलरामौ वा, अथवा अहं न जानामि कुत्र अस्ति आम्, इति। आम्, भागवते दशमाध्याये, अष्टादशे स्कन्धे षट् दश षट् षोडशतमः षोडशः श्लोकः। वरं पुनः वदति वा किम् अस्ति? दशमाध्याये न किं लोकसिद्ध दो एवं किं तो लोकसिद्धाभिः, सिद्धाभिः क्रीडाभिः, लोकसिद्ध क्रीड़ाओं से, क्रीड़ाओं से अ, अ, क्रीडाभिः च चरतु, चरतुर्वने, चरतुः वने, तौ लोकसिद्धाभिः क्रीडाभिः एवं वने चरतुः, एवं वने चरतुः। चरतुः इत्युक्ते अ, चर रहे थे, वन में खेल, घूम रहे घूम रहे थे। लोक सिद्धा भी क्रीड़ा भी, लोक सिद्ध क्रीड़ाओं से वो घूम रहे थे वो दोनों, एवं अस्ति। एवं सिद्ध शब्द है भगवते एवं अपि श्रुतः इति। पुनः नित्यः निष्पन्नः इत्यपि अस्ति। जो सिद्ध शब्द का अर्थ क्या है? नित्यः, नित्यः इत्युक्ते सिद्धः, सः सिद्धः अस्ति इत्युक्ते ये तो सिद्ध हो गया, ये तो सिद्ध है, रेडी। पुनः सिद्धांतम इति वदन्ति, अन्ते सिद्धम, अंतिम में जो सिद्ध हुआ इत्युक्ते परम सत्यम इत्यर्थः, नित्यम नित्यः इत्यर्थः। निष्पन्नः, निष्पन्नः इत्युक्ते अन्ते यथा भोजनं सिद्धम् इत्युक्ते भोजनं निष्पन्नम् एवं उपपन्नम्, इति अर्थः। इति शब्दरत्नावली। यथा रामायणे सिद्धार्थः खलु सौमित्रिर्यश्चन्द्र विमलोपमं, यश्चन्द्र विमलोपम सिद्धार्थः खलु सौमित्रिर्यश्चन्द्र विमलोपमं मुखं पश्यति रामस्य राजीवाक्षं महाद्युतिं, सिद्धार्थं, सिद्धार्थः खलु सौमित्री, मुक्तः इत्यर्थः, मुक्तः इत्यपि अर्थः अस्ति अत्र। ये सिद्धार्थः खलु, येषः मुक्त, मुक्त ही है ना, मतलब अर्थ सिद्ध हो गया। यथा सिद्ध भोजनः सिद्धार्थः, अर्थः इत्युक्ते यत् प्राप्तव्यं सः अर्थः इति। जो पाने के लिए जो चीज है वो सब कुछ अर्थ है, ऐसा हम मानते हैं। तो
चतुर्विधफलपुरुषार्थम् इति तत्र यथा उच्यते फलपुरुषार्थेषु चतुर्थं पुरुषार्थं तत्र मोक्षः इति। एषः सिद्धार्थः इत्युक्ते सर्वं लब्धम् इति। फलपुरुषार्थाः एतस्य लब्धाः, अतः एषः सिद्धार्थः। सिद्धार्थः खलु सौमित्री, एषः सौमित्री सिद्धार्थः खलु। एषः तु चतुर्विधफलपुरुषार्थं प्राप्तवान् एव खलु। यह चंद्र विमलोपमम, यह जो चंद्र चंद्र जैसा विमल, मल रहित, चंद्र विमलोपम, चंद्र के मल रहित जो गुण है, वैसा उपमान होने वाला राम के चंद्र विमलोपमम मुखम रामस्य पश्यति। मुखम पश्यति रामस्य, मुखम रामस्य मुखम पश्यति, मुख देखता है। राजीवाक्षम महाद्युतिम, राजीवाक्ष को देखता है। ये सिद्धार्थ है ना, इत्युक्ते मुक्तः इति। सिद्धः अर्थः यस्य मुक्तिः, धर्म अर्थ काम मोक्षाः संलब्धाः इति। इति हेमचन्द्रः, हेमचन्द्रः तत्र महाभारते रामायणे अस्ति इति हेमचन्द्रः एवं लिखितवान्। यथा भागवते अहो दानव सिद्धोऽसि, अहो दानव, दानव इत्युक्ते असुर यस्, दानव। असुरः। धन सिद्धोऽसि यस्य ते मतिरीदृशी, जैसे जिसका ऐसा मति होता है, वो सिद्ध, तुम सिद्ध हो एवं किमपि उक्तम अस्ति। पक्वम इति, पक्वम इत्युक्ते पका हुआ, उसको भी सिद्ध कहा जाता है। यथा समन्तुः पर्युषितं पुनः पुनः सिद्धं भोज्यमन् मन्यत्र परि पर्युषितं पर्युषितं नाम परिपक्व अपि वदति खलु। परिपक्वं, पुनः सिद्धं, पुनः सिद्धम् अभोज्यं, पर्युषितम् इत्युक्ते परिपक्वं नास्ति। पूति पर्युषितं च यत् इति तत्र आगतम् आसीत् खलु पोल्यूषितम् भगवद्गीतायां। इत्युक्ते पोल्यूटेड्। प्रायशः तथैव अस्ति। जानामि, हम्म? अहं तामस पृच्छामि। आहार तत्र किं कुत्र आगच्छति? गुणत्रयविभागयोगे आगच्छति वा? न, अहं तत् न जानामि पर्युषितं कुत्र आगच्छति। अहं तु पृच्छामि। पर्युदूषणम् इत्युक्ते पोल्यूटेड्, हा, पर्युषितं न जानामि। प्रदूषण इत्युक्ते पोल्यूशन्। तत्तु भोजनस्य विषये कुत्र आगच्छति? भोजनस्य विषये हम्म? यथा तत्तामसमुदाहृतम् इति। यत्तु यत्तु कामेप्सुना कर्म अनुबन्धं क्षेम हिंसा रागी कर्म फलप्रेप्सु युक्त। कुत्र भोजनस्य विषये अस्ति खलु? कस्मिन् अध्याये अस्ति? हम्म? श्रद्धात्रयविभागयोगे अस्ति वा? आहारस्वपि सर्वस्य त्रिविधो भवति प्रियः, तपस्तथा यज्ञं तपस्तथा दानं तेषां भेदमिमं शृणु। आहार, यज्ञ, दान, तपः, इन तीनों में, ये आहार यज्ञ दान तप, इन चारों में तीन प्रकार के भेद होता है। तत्र प्रथमः आहारः आयुस्सत्व बलारोग्य सुख प्रीति विवर्धनाः, रस्या स्निग्धा स्थिरा हृदया आहारः सात्विक प्रियाः, सत्त्वं ललवणात्युष्ण तीक्ष्ण दंष्ट्रविदाहिनः, आहारा राजसश्रेष्ठा दुःखशोकामयप्रदाः, यातयामं गतरसं पूतिपर्युषितं च यत्, उच्छिष्टमपि चामेध्यं भोजनं तामसप्रियम्। अत्र अस्ति पर्युषितम् इत्युक्ते, पूति इत्युक्ते दुर्वासनायुक्तं, पर्युषितं नाम यत् बहुकालं स्थापितम् इति, पर्युषितम् आमां इत्युक्ते तत्, हा, यत् यस्य तामसभोजनं। एतत् जातं, तस्य कालः समाप्तः भोजनस्य, आम्, बहुकालानन्तरं खादामः चेत् तत्र दोषः भवति तस्य अन्तः, तत्तु पर्युषितम् इति। हा, एवम् एक प्रहरपर्यन्तं यदि हम्म। तिष्ठति
एक अष्टमोध्याये अस्ति आहारविषये, यत्र आहारविषये सात्विक तत्र अस्ति खलु, तदेव आहार। अत्र उच्यमानम् अस्ति। पर्युषितं पुनः सिद्धम् अभोज्य, पर्युषितं पुनः सिद्धं, पर्युषितम् इत्युक्ते जो खाना का टाइम हो गया वो पुनः पुनः सिद्धम, फिर से जो बनाया गया, यथा पुनः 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 तदेव करोति इति। इत्युक्ते एकवारं करणीयं, श्वः तदेव उष्णं कृत्वा खादामः, परश्वः अपि तदेव उष्णं कृत्वा खादामः, एवं कुर्मः चेत् तमोगुणः अधिकः भवति, तत् न भुङ्क्तव्यम् इति। पुनः सिद्धम् अभोज्यम् अन्यत्र अभोज्यमन्यत्र हिरण्योदक स्पर्शात्, भोज्यम् अन्यत्र हिरण्योदक स्पर्शात् इति श्रद्धा तत्वं, श्राद्ध तत्वं, श्राद्ध तत्वं, श्राद्ध में ऐसा तत्व एवं श्राद्धे एवं न कर्तव्यम् इत्यपि नियमः। मंत्र सिद्धि विशिष्टा, मंत्र सिद्धि विशिष्टा, कोई मंत्र सिद्धि की, मंत्र सिद्धि जिसको है वो मंत्र सिद्धा सिद्धा इति। जिसको यथा अ, तत्र मंत्र द्रष्टा इति वदन्ति, मंत्र को देखने वाला मंत्र सिद्धा। यथा अथ मंत्र सिद्धे रूपा रूपायाः, मंत्र सिद्धे है उपायः, मंत्र सिद्धि के लिए उपाय है। गौतमीये सम्यगनुष्ठितो मंत्रो यदि सिद्धिर्न जायते, अच्छे तरीके से अनुष्ठान हुआ मंत्र का लेकिन सिद्धि नहीं मिल रही है, सम्यग अनुष्ठितो मंत्रो यदि सिद्धिर्न जायते पुनस्तेनैव कर्तव्यं ततः सिद्धो, पुनः पुनः तेनैव कर्तव्यं ततः सिद्धो भवेत्। किमस्ति, कुत्र अस्ति, पुनस्तेनैव ततः सिद्धो न संशयः, पुनः पुनः सिद्धिः न भवति चेदपि पुनः तेनैव मन्त्रेण अनुष्ठानं कर्तव्यं, ततः कर्तरि सिद्धो भवति। न संशयः। ओ, सम्यक् न श्रूयते वा? तिष्ठतु, हा, गावः किञ्चित्। समागत्य हा, किञ्चित् मम ध्यानम् आकर्षयन्ति तत्र। हा। हम्म। अस्तु, अत्र किम् अस्ति, अहो दानम्, एतत् सर्वं जातं। पुनः पुनरनु पुनरनुष्ठितो मन्त्रो यदि पुनरनुष्ठितवान्। सिद्धिर्न जायते, पुनरनुष्ठितो मन्त्रो यदि सिद्धिर्न जायते, तत्र किं पुनः अग्रे वदन्ति, पुनरनुष्ठितो मंत्रो यदि सिद्धिर्न जायते, फिर से मंत्र अनुष्ठान किया तब भी सिद्धि नहीं मिला तो पुनस्तेनैव कर्तव्यं ततः सिद्धो न संशयः इति। पुनः पुनस्तोनुष्ठितो मंत्रो यदि सिद्धिर्न जायते उपायास्तत्र कर्तव्याः सप्त शंकर भाषिताः। तत्र शंकर भाषिता न श्रूयते। कथं प्रथमम् आरभ्यते, सम्यग् अनुष्ठितो मन्त्रो यदि सिद्धिर्न जायते पुनस्तेनैव कर्तव्यस्य ततः सिद्धो भवेत्, भवेत् ध्रुवम् इति आदौ। पुनरनुष्ठितो मन्त्रो यदि सिद्धिर्न जायते पुनस्तेनैव कर्तव्यः, ततः सिद्धो न संशयः। मंत्र पहले अच्छे तरीके से अनुष्ठान किया, सिद्धि नहीं मिला, फिर से उसी से अनुष्ठान करो, सिद्धि, शाश्वत सिद्धि मिल जाता है। फिर भी नहीं मिला, यदि सिद्धिर न जायते पुनस्तेनैव कर्तव्यः ततः सिद्धो न संशयः, तब सिद्ध हो जाता है, उसके बाद संशय नहीं है कोई। पुनस्तोनिष्ठितो मंत्रो यदि सिद्धिर्न जायते, पुनः अनुष्ठानं क्रियते चेत् सिद्धिर्न जायते उपायास्तत्र कर्तव्याः सप्त शंकर भाषिताः, शंकरेण उक्ताः सप्त उपायाः कर्तव्याः, सात उपाय करना चाहिए। ब्राह्मणं रोधनं वश्यं पीडनं पोष
पोषशोषणं दहनान्तं क्रमात् कुर्यात् ततः सिद्धो भवेन्मनुः ब्राह्मणं वायु ब्राह्मणं रोधनं ब्राह्मण रोधनं वश्यं पीडनं पोषणं दहनम् इत्येवं षट् दहनम् दहनम् अन्तम् इति किमपि सप्तमम् एतत् सर्वं कुर्यात् इति ब्राह्मणं वायुवीजेन यथानुक्रमयोगतः ब्राह्मणं वायुवीजेन यथानुक्रमयोगतः तस्मात् तन्मन्त्रं यन्त्र अखिल अलिख्य तन्मन्त्रं यन्त्र अलिख्य सिद्धकर्पूर कुङ्कुमैः उशीरचन्दनाभ्यान्तु मन्त्रं सङ्ग्रथितं लिखित उशीरचन्तु मन्त्रं सङ्ग्रथित मधुतोया तल्लिखितं भवेत् क्षीर आज्य मधुतोयानां मध्ये तल्लिखितं भवेत् पूजनाज्जपनाद्धोमात् भ्रामितः सिद्धिदो भवेत् भ्रामितो यदि न सिद्धः स्यात् स्यात् रोधनं तस्य कारयेत् भ्रामित से सिद्धि नहीं हुआ तो तत्र भ्रामितं नाम किमपि लेखनम् अपि किमपि उच्यते वायुरोधनम् इत्यपि वायुवीजेन यथानुक्रमयोगात् तन्मन्त्रं यन्त्र यन्त्र आलिख्य सिद्धिकर्पूर कुंकुमैः उस मंत्र को कर्पूर कुंकुमों से लिखना चाहिए कहीं उशीर चंदनाभ्यान्तु चंदनों से मंत्र संग्रथितम लिखेत क्षीराज्य मधु तोयानाम क्षीर आज्य मधु तोयानाम मध्ये तल लिखितम भवेत उसके बीच में क्षीर आज्य मधु तो पानी इसमें लिखना चाहिए तदपि कथम इति सम्यक् रूपेण ये एतत् जानन्ति तेषां समीपे एव ज्ञातव्यम् अहं तु तदा स्पष्टतया एतेषाम् आशयः ज्ञायते इनका आशय तभी पता चलता है एतत् केवलं ट्रांसलेशन अस्ति किन्तु वास्तविक अर्थं नास्ति एतस्य श्लोकस्य पुनः पुनः पूजनात् जापनात् धूमात् भ्रामित सिद्धिदो भवेत पूजन से जापन से होम से भी भ्रामितः जो भ्रमणं ब्राह्मणम् इति यः करोति सः सिद्धिदो भवेत सिद्धि मिलता है यथा प्रायशः एवं स्यात् मधु घृत इत्यादिषु एवं लिखामः चेत तत्क्षणं तत् नष्टमपि भवति उसी क्षण वो नष्ट भी होने लगता है इत्युक्ते तत् लिखामः चेत् किं भवति हस्तेन लिखामः तत् तत्र मुद्रितं न भवति इति आम उसको लिखते हैं तो मुद्रित नहीं होता है एवं किमपि ब्राह्मणम् इति चिन्तयामि अहं सम्यक् न जानामि कारयेत् सारस्वतेन बीजेन एकं पादं स्थापितं सारस्वतेन बीजेन किमस्ति कुत्र गतम् एतत् लब्धम् सिद्धिदो भवेत् सारस्वतेन बीजेन संपुष्टीकृत्य संजपेत सारस्वतेन रोधनम तस्य कारयेत रोधन करना चाहिए संपुष्टिम संपुष्टि संपुटीकृत्य बीजेन संपुटीकृत्य सारस्वत बीजे से संपुटीकरण करके संजपेत इत्युक्ते ए अत्र गावः
अस्तु समयः जातः अहं श्वः वदामि गृहस्य अन्तः गोलक्ष्मी प्रविष्टा अस्ति सर्वेपि गावः आगमिष्यन्ति अस्तु एवमस्ति पश्यतु अस्तु सः बहिः गच्छति बहिः दद्मः अन्तः ददामः चेत् हा अस्तु अत्र एवमस्ति सम्यक् अन्तः आगच्छति। बहवः सन्ति खलु गावः अस्तु ददातु अत्रैव अस्ति अस्तु गुडं खादति अस्तु गोग्राससमर्पणं सञ्जातं मध्ये अस्तु अधुना समयः अपि सञ्जातः अहम् अग्रे किञ्चित् कार्यमस्ति अहम् अनुवर्तयामि अस्तु अद्य समापयामः नमस्कारः, कथमस्ति? नमस्कारः अनुराग् महोदय वदतु कथमस्ति भवान्? अहं तु सम्यक् एव अस्मि अस्ति इतोपि सर्वं कुशलं चलति? किम् सर्वं कुशलं चलति? सर्वं कुशलं चलति करोतु अस्तु तर्हि। अधुना भवान् कथमस्ति अहमपि योग्यः एव अस्मि। अहमपि सम्यक् एव अस्मि। अधुना उत्थितवान् इति भाति खलु नास्ति नास्ति, स्नातानुलिप्तः। ओहो स्नातः अस्ति अधुना एषः कासः किं करोति वर्तते वैष्णव तद्वशात्। कासः वर्तते खलु तद्वशात् ध्वनिः तथा श्रूयते। किम् वर्तते कासः अस्ति प्रायशः अस्तु भवतु वैष्णवी भगिनी कथमस्ति कुत्र अस्ति किं करोति भारतं प्रति अहं कदापि सम्यक् अस्मि समागता भो। वा तत्रैव अस्ति वा तदेव न सुमधुरम् अस्ति अत्रैव इति अस्मि। विदेशमेव सुमधुरम् किञ्चित् अस्ति स्वदेशम् कार्यमस्ति भो। इतः अहं जानामि हा, भवान् तादृशमेव वदति इति। न समागता इतोपि आम् नास्ति परन्तु यानेन विदेशे टिकेट् बुक् कृतवती अत्र किन्तु न्यूनतया प्रेसिडेण्ट् आगतवान् तर्हि किञ्चित् किञ्चित् अस्ति आम् क्लेशः अस्ति आगन्तुम् सुलभेन सुलभेन गमनं कर्तुं न शक्नुमः। ओहो एषः प्रेसिडेण्ट् एषः ट्रम्प् किञ्चित् कष्टं ददाति वा कष्टं न ददाति परन्तु हम्म? कष्टं भवति। गमनागमनार्थं आम् हम्म, परन्तु अहम् अत्र कुशली अस्मि बहु गानं शृणोमि, गानं गायामि, कार्यमपि करोमि। हम्म, तर्हि भवती आगच्छतु कदापि अत्र समयः अस्ति चेत् अवश्यं भो। चर्चां करोतु टिकेट् अपि बुक् कृतवती परन्तु चर्चायां तत्र अत्रापि मैसूरुनगरे अपि आगन्तुं शक्नोति तदपि उक्तम् आम् एव आम् चर्चायामपि आगच्छतु इति अवश्यं भो। यदि समयः भवति आम् भवती अपि प्रयत्नं करोमि। स्वमतान् वदतु अथवा स्वयं यत् पठति तत् एतेन सह लिङ्क् करोतु आम् हम्म, तदपि अस्ति अत्र संस्कृतभाषी प्रेमरूपेण अस्ति बहूनि जनाः अत्र ओहो तत्
पृच्छन्ति यत्र संस्कृतमिति भाषा अस्ति वा, भवती जानाति वा इति पृच्छन्ति। अहं वदामि ओहो किञ्चित्। प्रेम्णा पश्यन्ति तर्हि वदतु अस्माभिः सह अत्र प्रज्वला इति एकः अस्ति महाद्भुतः अस्ति सः आं भवत्याः यूट्यूब् अद्भुतः अस्ति चानल् सः लिङ्क् प्रेषितवती अहम्। ओहो एवं वा आम्। अस्तु अधुना कार्यं किञ्चित् समारब्धवान् यूट्यूब् मध्ये आम्, प्रायशः 10 वीडियोस् भवन्ति अधुना एकं नूतनं स्थापितवान् खलु आम्, बहु तत्तु मम बेसिक् वाच् लेटर् मध्ये किन्तु अस्ति। हा? आम्, तत्तु मम वाच् लेटर् लिस्ट् मध्ये अस्ति। ओ वाच् लेटर् मध्ये अस्ति हा अस्तु तत् तादृशं प्रायशः 10 वीडियोस् भवन्ति अधुना द्वितीयं निर्माणं कुर्वन् अस्मि ततः ओ एवं। पूर्वं युगादिपर्वणः किञ्चित् संस्कृतिपरिचयः पर्वस्य परिचयः इत्येवं वीडियो कर्तव्यम् इति अस्ति संस्कृतेनैव किन्तु सत्यम्। स्वरूपं तत्र स्क्रिप्ट् बहु लेखनीयमस्ति इन्फार्मेशन् बहु अस्ति तद्विषये आम्, युगादिविषये बहुविधचिन्तनम् अस्ति पुनः उत्तरभारते युगादिपर्वस्य तत्र आचरणं कदाचित् न भवति कदाचित् केचन मकरसङ्क्रान्ति एव तत्र नूतनवर्षम् इति आचरणं कुर्वन्ति केचन एवमेवं केचन पुनः युगादि किञ्चित् कालानन्तरं सौरमानयुगादि चान्द्रमानयुगादि इति भिन्नमस्ति युगस्य आम्, आदिः युगादिः इति पुनः मार्गशीर्षमासस्य आरम्भः एव युगादिः इति कदाचित् उच्यते अथवा क्षम्यतां ग्रीष्मवर्ष शरदृतु युगादि इत्युक्ते किं नूतनवर्षं वा? युगादि युगस्य आदिः युगादिः इति यथा हा, वसन्त ऋतुः आरभ्यते खलु हा, हा, वसन्त ऋतोः प्रथमं दिनं युगादि इति ओ, हा, हा, आम्, वसन्त ग्रीष्म वर्ष शरत् हेमन्त शिशिर इति षट् ऋतवः सन्ति तत्र प्रथमतया वसन्त ऋतुः एव गणनां कुर्मः खलु वसन्त ऋतोः आम्। हम्म? अत्र तु मम प्रोफेसर् वेस्ट् बेङ्गाल् तः अस्ति। सः अपि आ, उक्तवान् तत्रापि नूतनवर्ष उगादि तस्मिन्नेव दिने आगच्छति इति। कस्मिन् दिने वसन्त ऋतु दिने वा आम्, उगादिदिने शुभ नववर्ष इति वदति। आ, इत्युक्ते नूतनवर्षम् इति विविध आचरणमस्ति शरत् ऋतोः समये नूतनं वर्षम् इति आचरणम् अस्ति आम्, आ, आ, वर्षा ऋतोः समये वर्षा ऋतु नास्ति पुनः एतस्मिन् समये किं मार्गशीर्षमासे नूतनवर्षम् इत्यपि तत्र आचरणमस्ति प्रायशः किन्तु चान्द्रमान इदानीं सैन्टिफिक् केलेण्डर् मध्ये 21 मार्च् इति स्प्रिङ्ग् इक्विनाक्स् इति अस्ति। तस्मिन् दिने रात्रि अहरात्रि ఈక్వల్ भवति, समानकालेषु भवति। हा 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 तदेव तत् अगस्ट् 21 दिनाङ्के भवति इति हा तत् कुत्र आचरन्ति तथा दिनं रात्रिश्च समानं भवति सेम् टाइम होता है वो आम्, वो तत् किं तत् विषु इति वदन्ति प्रायशः तस्मिन् तस्य कृते अहं न अगस्ट् जानामि। मध्ये आगच्छति इदानीं इति सैन्टिफिक् केलेण्डर् मध्ये एवं भवति। 21 सैन्टिफिक् कैलेण्डर् मध्ये मार्च् किमस्ति 21 मार्च् स्प्रिङ्ग् भवति इति, स्प्रिङ्ग् इक्विनाक्स् स्प्रिङ्ग् मध्ये वसन्त ऋतौ प्रथमदिनं 21 मार्च् अस्ति। तस्मिन् दिने रात्रि अहरात्रि समानकाले भवति इति। इति एवं सैन्टिफिक् कैलेण्डर् अस्ति वा आम्, सैन्टिफिक् मध्ये वदन्ति वा
तर्हि अहं कुत्रचित् पठितवान् अत्र एक कालस्य विषये तत्र दिनाङ्कः कश्चन उक्तः, दिनाङ्कद्वयम् उक्तं, तत्र एवं किमपि भवति इति। अधुना पुस्तके कुत्र पठितवान् इति विषये पश्यन् अस्मि। प्रत्येकवर्षे द्विवारम् एवं भवितुम् अर्हति खलु। द्विवारम् एवं भवति। आम्, अहोरात्र आम्, सत्यम्। समाप्य। आम्। अत्र लभ्यते वा? पश्यन् अस्मि। शतायुर्वेद द्रव्यकर्म अस्तु, अधुना न लभ्यते। ओहो, अत्र लब्धम्। अक्टोबर् मार्च् 21, अक्टोबर् 18 इति। आम्, मार्च् 21, अक्टोबर् 18 प्रायशः तत्र किमस्ति, विषु इति शब्दः एकः अस्ति खलु। विषु इति शब्दः आम्, प्रातः पुनः सायं द्वयमपि समानं भवति इत्यर्थः अस्ति विषु इति। एवमपि विषु इत्यपि आरम्भं तस्य युगादिपर्वणः आचरणं कुर्वन्ति इति। विषु कहकर भी आचरण करते हैं। समरात्रं दिने काले विषुवं च तत्। समरात्रं दिने काले, समरात्रं दिने, दिनं रात्रि च समानं भवति चेत् विषुवं च तत्। द्विवारम् एतद् आगच्छति। सेप्टेम्बर् 23 पुनः मार्च् 21। एतत् सौरमानम् अस्ति इति भासते। सौरमानम् अस्ति एव। अहं न जानामि, किन्तु तुला संक्रमण विषु अक्टोबर् एप्रिल् 14 समीपे आचरणं कुर्वन्ति। किन्तु अत्र किमस्ति, आधुनिकवैज्ञानिकानां गणना यथा भवति तत्र किञ्चित् किमस्ति, अधुनातन ये पञ्चाङ्गं लिखामः अथवा गणितं ये कुर्वन्ति, तत्र प्रत्येकस्मिन् 6 संवत्सरेषु नक्षत्रादीनां व्यत्यासः भवति इति कारणतः नक्षत्रादियों का पोजीशन चेंज होता है। इसीलिए थोड़ा बहुत काउंटिंग में परिवर्तन करना होता है, ऐसा नियम था। वो सभी लोग नहीं करना छोड़ दिए। यथा पूर्वं यथा गणनां कुर्वन्ति तथैव कुर्वन्तः सन्ति केचन इत्यपि अस्ति। एतत् अतः अधिकमासं वा? अधिकमासः इत्येव न, 6 संवत्सरेषु बहु परिवर्तनम् आगच्छति इति। बहुत सारे ओ, परिवर्तन होते हैं नक्षत्र ग्रह इत्यादियों में। तत्र 6 संवत्सर अथवा तत्र न श्रूयते। कथमस्ति भगिनी, श्रूयते वा? सम्यक् अस्ति। आम्।
तेषां प्रायः नेट्वर्क् सम्यक् नास्ति। आम्, एतावत् पर्यन्तं श्रूयते, परन्तु हा किं जातं न जानामि। हा आमाम् अतः भवती कथमस्ति? आम् अहमपि सम्यक् अस्मि। कः राज्यमध्ये अस्ति भवती? अहम् इदानीम् अयोवा मध्ये अस्मि। आयो तत्तु कुत्र अस्ति? वेस्ट् कि ईस्ट्? एतत् मिड्वेस्ट् इति वदन्ति। हा केनडातः पार्श्वे अस्ति प्रायशः। ओ अहं कुत्रापि न गतवती। अहं हा केवलं मम गृहं, मम कार्यशालां जानामि। हा हा आम् इदानीं तु भवती स्टूडेण्ट् वीसा उपरि अस्ति खलु? आम्, सत्यम्। तर्हि गन्तुं शक्नोति केनडा। अनन्तरम् H1 यदि आगच्छति तर्हि किञ्चित् किं स्टेम्पिङ्ग् करणीयं आम्, तत्सर्वं भवति। सत्यं। परन्तु मम किञ्चित् भ्रमणार्थमपि किमपि इच्छा अपि नास्ति। हा हा इदानीं तु अम् सम्यक् वातावरणं भवितुम् अर्हति आम्, समर् समये सत्यम्। उष्णं समये आमां गच्छतु किञ्चित्। शीतकालं तु बहु आसीत्, हा परन्तु हा इदानीं सम्यक् अस्ति। वेन्कूवर् सम्यक् अस्ति तत्र। आम्, आम् श्रुतवती। तत् समीपे अस्ति वा? तत्तु केनडा मध्ये अस्ति। हा अ, तत् तत् तं पार्श्वे अस्ति वा? केनडस्य कः बहु भागः? पार्श्वे इति नास्ति। 8-9 होराः भवति हा इति हा हा बै रोड् प्रायशः। खलु? आम्, आम्। तर्हि समीपे एव अस्ति। बहु दूरं सत्यम्। न वक्तुं शक्नुमः एतावत् खलु सम्यक् अस्ति आम्। गच्छतु प्रयत्नं वेन्कूवर्। करोमि, परन्तु गन्तुम् इच्छा अपि न आगच्छति मम। हा हा आमां चिन्ता नास्ति यदा समयः लभ्यते तदा गच्छतु खलु अभ्यासः अपि बहु आम्, मनसि तु सदा भारतीयविषयेषु एव चलति। किञ्चित् गायनं करोमि, सदा लैव् भवति कुत्रचित्। ओ आम्, इत्युक्ते कुत्रापि तत्तु किमपि भवत् फ़ोन् अथवा लेप्टाप् मध्ये लैव् हा कान्सर्ट् चलति, अहं तदेव शृणोमि। हा सत्यं सत्यं भवती कुत्रापि भागमपि गृह्णन्तुं शक्नोति खलु तत्र तु बहु प्रोग्राम् भवति। आम्, अत्र अ अ, किञ्चित् दीपावली इति दिन हा हा किञ्चित् मन्दिरे इवेण्ट् भवति चेदपि गत्वा गायनं करोमि। मन्दिरे सर्वं बहु कार्यं भवति कार्यक्रमं सत्यं, भवति सत्यं। आमां सम्यक् सम्यक् बहुवारं गतवती। मम प्रोफेसर् अपि सर्वे भारतीयाः एव हा अस्ति। हा, बहु सम्यक् तर्हि तदर्थं एकं प्रोफेसर् मृदङ्गवाद्यं ओहो करोति। अरे वाह आम्। बहु सम्यक् अहं तर्हि गायनं करोमि, सः मृदङ्गं अरे वाह करोति। भवती आम्। यथा अस्ति तथा तथैव किं वातावरणं सर्वं लब्धं खलु सत्यम्। आम्। तत्तु तर्हि भगवत्कृपा एव। तस्य सत्यं ए एत् सत्यं ए एतादृशं गुरु प्राप्तम् इति मम हा सन्तोषः एव। आम् किमपि परिवर्तनं न जातं यदि परिवर्तनं जातं तर्हि सम्यक् परिवर्तनम् अभवत् खलु आम्। सत्यम्। भारतः बहु सम्यक् आनन्दः सम्यक् कदा कदा प्रेषयतु किञ्चित् यदि रेकार्डिङ्ग् अस्ति चेत् अवश्यं भगिनि। हा, खलु आम् एका अस्तु एका कुचिपुडि भरतनाट्यं नाट् नट् नाट्य अपि अस्ति। हा हा नटी, आम्, सा अपि आगच्छति बहुवारम्। अहं आम् गायनं करोमि, सा नटनं ओ करोति। ओ, सम्यक् भवति। आम्। बहु सम्यक् आम् संस्कृतस्य अपि प्रसारं करोतु तत्र
आम्, अत्र तु अत्र अमेरिकजनाः अपि पृच्छन्ते कति भाषाः जानाति, संस्कृत एतत् किम् अस्ति? अत्र यूट्यूब् मध्ये बहु दृश्यते, तेन जिज्ञासा अपि अस्ति। आमाम्, अहमपि कोयम्बत्तूरु गतवती। तत् सद्गुरु आश्रमः अस्ति खलु, तत्र ओह! ईशा आश्रमम्। महाशिवरात्रि मध्ये गतवती वा? आमाम्, तर्हि तत्र सार्धजनाः सर्वे, यावत् 1,00,000 उपरान्त् सर्व तत्र जनाः सन्ति। सार्ध सर्वं विदेशीजनाः। आम्। तर्हि तेषामपि बहु एवं संस्कृतभाषाविषये कुतूहलं भवति। अहमपि बहुजनाः कृते उक्तवती, तत् अस्माकम् एवं पठत् संस्कृतम् एवं अस्ति, चेनल् पश्यतु। बहुजनाः आम्, किमर्थं तत्र बहु श्लोका अपि ते वदन्ति खलु ईशा आम्, आश्रमे। तो ते सर्वे बहु सम्यक् रीते वदन्ति। आम्, सम्यक् विदेशी जन अध्ययनमपि कुर्वन्ति, नोट्स् बहु लिखित्वा सर्वं संस्थाप्य पठन्ति। हा, तेषां बहु एवं अस्ति पठितुं। सत्यमेव। संस्कृतविषये कुतूहलम् अस्ति, पठितुं जिज्ञासा भवन्ति एवं। आम्, रष्या मध्ये अपि बहु जनाः अस्ति, हा, भारतम् आगन्तुम् इच्छन्ति। हा, हा, सत्यं। रष्यन् भाषा संस्कृत समान एवम् अस्ति एवम् अहं श्रुतवती कुत्रापि। पूर्वं डुओलिङ्गो मध्ये रष्यन् द्वि द्विमासीय कोर्स् हा, कृतवती, हा, परन्तु हा, बहु सुलभं भासते संस्कृतं हा, किञ्चित् ज्ञात्वा। साम्यता अस्ति खलु। अहम् एवं सत्यम्। श्रुतवती, तत्र रष्यन् संख्या भवति खलु, नम्बर्स्। आम्, तत् तु बहु एवमेव भवति। सम्यक् संस्कृतभाषे समान। यदि अस्ति। हा, हा, अहम् एवं श्रुतवती, सत्यं। आम्, ते आर्यन् एव सन्ति खलु अस्माकं देशे। आम्, पूर्वे आम्, खलु आर्यन् आगता, तत् रष्यातः सर्वम् आगता खलु तत्। सत्यं। ते- भारतदेशे एव किञ्चित् संस्कृतविरोधिनः सन्ति हा, किञ्चित्, हा, परन्तु बहु विदेशीजनाः प्रियं हा, कुर्वन्ति। जर्मनी मध्ये अपि संस्कृतस्य बहु एवं चाहना अस्ति तत्र, जर्मनी मध्ये। सत्यं, हा, सत्यम्। सत्यम्। अस्तु, अद्य तु शनिवासरे रात्रसमये खलु। आम्, सत्यम्। हा, इदानीं दशवादनं भवति। हा, समयस्य परिवर्तनं तु अभवत् खलु। आम्, तत्तु मार्च् 9 दिने अभवत्। हा, आमां, सत्यम्। अस्तु, बहु भवती मिलित्वा बहु सन्तोषः। बहु मह्यमपि दिनान्तरम्। आम्, आं, सत्यं, बहु दिनानन्तरम्। इदानीं तु रात्रौ सम्भाषणमपि बहु न भवति खलु, अतः आम्। अत्र आगच्छतु यदि समयः अस्ति चेत्। मम तु समयः प्रतिदिनम् अस्ति, परन्तु यत् टेलिग्राम् मध्ये नोटिफिकेशन् आन् अपि करोमि, परन्तु यदा लैव् स्ट्रीम् अ, आरम्भं भवति तत्समये नोटिफिकेशन् न आगच्छति। ओ, मया तदर्थमेव मिस् दूरवाणीं, करोमि। आम्। हा, मया दूरवाणीं मध्ये अपि एवं बहुवारं भवति, अहं नोटिफिकेशन् बहु मम विलम्बे केलेण्डर् मध्ये आगच्छति। स्थापयित्वा अलार्म् अपि कृतवती, परन्तु मह्यं 5 केलेण्डर् अस्ति बहूनि एप्स् मध्ये। मिस् भवति। आम्, आमाम्, किन्तु इदानीं प्रायः भविष्यति। एवं भासते मह्यं प्रतिदिनं भवितुम् आम्, अर्हति। तर्हि पश्यतु सत्यमेव। एकवारम् आगत्य। आम्, एकम् अलार्म् सेट् करोमि फ़ोन् मध्ये। आमां, सत्यं, अत्र सत्यं। तु शनिवारः अस्ति, तदर्थं चेक् कृतवती। नार्मल् वीक् डेस् मध्ये अहं न हा, पश्यामि। आम्, सत्यं,
कति वादने शयनं करोति, निद्रां करोति अ, प्रतिदिनं? अहं प्यारललि किञ्चित् कार्यशालायां किञ्चित् चलति तत् हा, समाप्य शयनं करोमि किञ्चित् किमपि शेड्यूल् इति नास्ति। एवं नास्ति खलु? हा, हा। किमर्थं तत्र सर्वे जना 10 वादने तो बहु विलम्ब आम्, एवं अत्र तु भासते। जनाः बहु प्लान्ड् भवति परन्तु अहं तादृशं नास्मि। मम हा, प्रोफेसर् अपि भारतीयाः बहूनि सन्ति। ते अपि हा, मम सदृशम् एवमेव हा, करोति। सत्यं, हुँ। सत्यं। सम्यक्, सम्यक्। मह्यमपि बहु आनन्दः अभवत्। भवत्या साकं बहु सम्यक् वार्ता अभवत् इदानीं। बहु सत्यम्। दिनानन्तरम्। आमाम्, अस्तु। कोऽपि आम्। आगतवान्। हा, हा, अस्तु, अस्तु। कार्यं करोतु। शुभरात्रि भवत्याः कृते। आम्, शुभरात्रि। आम्। श्रीकृष्ण। पुनर्मिलामः भगिनि। पुनर्मिलामः। श्रीकृष्णार्पणमस्तु।